सर्वकर्मफलत्यागं ततः कुर्यादात्मवान् श्रेयो विज्ञानमभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मत्भक्तः प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः बुद्धो यस्य च मे प्रियः अन्वेषास्तिर्दक्षकारुणायिनो तदव्यतः सर्वारम्भपरित्यागी यो मत्भक्तः मे प्रियः शुभाशुभपरित्यागी भक्तिमान् यस्य मे प्रियः चमश्चत्रौ च मित्रे च तथा